श्रीगुरुभ्यो नमः हरिः ओम् अथ श्रीसत्यसङ्कल्पतीर्थस्तुतिः मन्त्राक्षताप्रदानेन श्रियपत्याभिधैर्बुधैः द्युमणिं कारयामास सत्सङ्कल्पो भवेन्मुदे क्षामकाले करजिज्ञां द्वादशाब्धं तपश्चरन् अन्नदानञ्च यच्चक्रे सत्सङ्कल्पो भवेन्मुदे महीशूरमहाराज प्रार्थनानुगुणञ्च यः महीशूरपुरावासः सत्सङ्कल्पो भवेन्मुदे सत्यसन्तुष्टतीर्थेभ्यो ददौ तुर्याश्रमं च यः तत्संसेवितपादाब्जः सत्सङ्कल्पो भवेन्मुदे हरिपादोद्भवा गङ्गा पावनीयस्य सन्निधौ दृश्यते अद्यापि तद्भक्तैः सत्सङ्कल्पो भवेन्मुदे गुरुराजाभिदो विप्रः गुत्तलान्वयजः सुधीः यत्सेवया यतिरभूत् सत्सङ्कल्पो भवेन्मुदे यो भक्त्या भजते नित्यं सत्यसङ्कल्पसद्गुरून् श्लोकषट्कं पठन्तस्य शत्रुषट्कजयो भवेत् इति श्रीमत्सत्यात्मतीर्थविरचित श्रीसत्यसङ्कल्पतीर्थस्तुतिः।